नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम् लघुसिद्धान्तकौमुदीम् अस्माभिः गतकक्षासु दशप्रत्ययाः अस्माभिः पठिताः। तेभ्यः तुमुन् त्वा लेप् क्त क्तवतु तव्यत् तव्य अणियर् यत् शत्रु एंड शानच् एते प्रत्ययाः अस्माभिः पठिताः। अद्य कृदन्ते एव ल्युट् प्रत्ययः एकः भवति। धातोः कृदन्त प्रत्ययम् उपयुज्य एकं भाववाचकं रूपं निर्मातुम् अस्य प्रयोगः भवति। तस्य विषये किञ्चित् बोधनं भवेत् इति कृत्वा अत्र वर्तते। भाववाचक शब्द बनाने के लिए ल्युट् प्रत्यय होता है। ल्युट् के लकार की संज्ञा हो करके टकार की भी संज्ञा हो जाती है। लशक व तद्धित से ल की संज्ञा हो जाती है। हलन्त्यम सूत्र से टकार की संज्ञा हो जाती है। तो बचता क्या है? यु इति अवशिष्यते। ततः यु इत्यस्य अनन्तरम् अण तस्य स्थाने अण प्रत्ययः आगच्छति। कथम आगच्छति? सूत्रानुसारम् अत्र न स्थापितं, किन्तु यत्र यदा सूत्रानुगुणं गच्छामः तदा पुनः प्रतिपादयिष्यामि। केन सूत्रेण लुट् प्रत्ययः, केन सूत्रेण अण् प्रत्ययः इत्यादिकं भवति। युवोरणाको इति एकं सूत्रं वर्तते, तेन यु इत्यस्य स्थाने अण् आदेशः भवति। तत् पश्यामः। नियमः। अस्य रूपं गमनम् इत्यादिकं रूपं भोजनं भक्षणम् इत्यादिकं रूपं कथं निर्मीयते इति चेत् मूलधातोः लुट् प्रत्ययः भवति। लुट् प्रत्ययस्य स्थाने अनन्तरम् अण् आदेशः भवति वा योरणाको। तेन गम इति धातु वर्तते। गम धातोः ल्युट् प्रत्ययः भवति। ल्युट् प्रत्ययं निष्कास्य ततः यु इत्यस्य स्थाने अण् प्रत्ययः उपयुज्यते। गम प्लस अण् गमनं, हस प्लस अनं हसनं, पठ प्लस अनं पठनम् इति रूपं भाववाचकं रूपम् अनेन निर्मीयते। तथैव धातोः अन्तिम यः अन्तिमः स्वरः तस्य स्थाने तथा उपान्ते यः ह्रस्वस्वरः तस्य गुणः भवति। अनन्तरं यत् सन्धिकार्यम् आवश्यकं तत् सर्वं भवति। श्रु इति वस्तुतः धातुः दीर्घः धातुः वर्तते। तस्य अन्तिमस्वरस्य किं भवति? गुणः भवति। कृ धातुः वर्तते, तस्य अन्तिमस्वरस्य गुणः इत्यादिकं कृत्वा करणम् इति भवति। रुद् धातोः उपान्त्यस्वरः उकारः वर्तते। उपान्त्यह्रस्वः स्वरः वर्तते उ, तस्य गुणः आदेशः भवति रो, रोदनम् इत्यादिकं रूपं भवति। भू इति धातु अन्तिमस्वरः अस्ति उ, तस्य गुणः कः इति चेत् ओ भवति। भू प्लस अनं सन्धिकार्यम् अयादि आदेशः भवति भवनम्। लि इत्यस्य लिख् इति धातोः उपान्त्यस्वरः ह्रस्वैकारान्तः स्वरः वर्तते इ, तस्य गुणः ले इति भवति। लेखनं जिजयनम् इत्यादिकं सर्वम् अत्र ज्ञातव्यम्। पुनः करणाधिकरणयोश्च इति एकं सूत्रं। नाम किं? करणे अर्थे नाम इंस्ट्रूमेंटल, तथा अधिकरणे नाम लोकेटिव् इत्यस्मिन् अर्थे अयं लुट् प्रत्ययः भवति। उदाहरणं किम्? एकम् उदाहरणं प्रतिपादयामि। यानं मीन्स् वाट्? यान्ति अनेन इति यानं, गच्छन्ति जनाः अनेन साधनेन इति यानं। तथैव एकम् अधिकरणवाचकम् उदाहरणम् अस्ति स्थानं। स्थानं नाम किं किं किम् इति कृत्वा स्थीयते यस्मिन् अथवा अस्मिन् इति स्थानं, जहाँ रहा जाता है। यहाँ अधिकरण में अधिकरण अर्थ में ल्युट् प्रत्यय हुआ। यानम इसमें इसमें भी ल्युट् प्रत्यय है, लेकिन वो करण अर्थ में है कि नहीं? यानम यान्ति अनेन इति यानम। स्थानं मतलब या स्थीयते अस्मिन् इति स्थानं। तथैव उपकरणम् आव्रियते अनेन इति आवरणम्, उपक्रियते अनेन इति उपकरणम्। तो तृतीयार्थक करणवाचक वहाँ
ल्युट् प्रत्यय होता है। तथैव नन्दिग्रहि पचादिभ्यो लुनिन्यचः इति अग्रे गत्वा एकः नन्द्यादिगणः वर्तते, तस्मिन् गणे बहवः शब्दाः भवन्ति। ग्रहि तथा पचि आदिगणाः तत्र वर्तन्ते। प्रत्येकस्मिन् गणे अ, बहवः शब्दाः भवन्ति, यथा नन्दयति इति नन्दनः, मदयति इति मदनः, दूषयति इति दूषणः, साधयति इति साधनः। तत्र एवम् अण् प्रत्ययः भवति, लुट् प्रत्ययं भूत्वा अण् प्रत्ययः तत्र आनीयते। ग्रहणं, ग्रह इति धातुविशेषः। पचनं, वपनं, चलनं, तपनं, भाषणं, शरणम् इत्यादीनि रूपाणि भवन्ति। अस्य उपयोगः कथं? ल्युट् प्रत्ययस्य इदं रूपं निर्माय अस्माभिः रूपं मया पूर्वं विभज्य प्रयोगः उक्तः आसीत्, स्मर्यते वा? प्रदर्शयति, अध्यापकः चित्रं प्रदर्शयति, अत्र साक्षात् क्रियापदस्य प्रदर्शयति इति रूपम् अस्माभिः उपयुक्तं, किन्तु क्रियापदस्य विभज्य प्रयोगः यदा क्रियते तदा तत्र विभज्य प्रयोग समये अस्य शब्दस्य नाम ल्युट् प्रत्ययान्त अथवा अण् प्रत्ययान्त रूपस्य उपयोगः भवति। उदाहरणं किं? प्रदर्शयति, दर्श इति धातु वर्तते, तत्र अण् प्रत्ययं कृत्वा प्रदर्शनम् इति रूपं निर्मीयते। अधुना नियमः एवं वर्तते, यदि भवन्तः वाक्यं विभज्य प्रयोगे कर्तुम् इच्छन्ति, विभज्य प्रयोगे क्रियापदस्य रूपं प्रदर्शयति इति अस्ति, नाम सरलं वाक्ये तस्य विभज्य प्रयोगे प्रदर्शनं करोति इति भवति। किन्तु यदा वाक्य उपयोगः एवं भवति तदा यत् कर्मपदं पूर्वम् आसीत्, नाम चित्रम् इति कर्मपदम् आसीत् खलु, तस्य कर्मपदस्य षष्ठी विभक्ति भवति। वाक्यं कीदृशं भविष्यति? अध्यापकः चित्रं प्रदर्शयति, अस्य विभज्य प्रयोगः क्रियते चेत् अध्यापकः चित्रस्य प्रदर्शनं करोति, एवमेव सर्वत्र करणीयम्। तथैव छात्राः व्याख्यानं शृण्वन्ति, अत्र शृणोति इति क्रियापदं, तस्य विभज्य प्रयोगं यदि कुर्मः चेत् श्रवणम् इति रूपं भवति। श्रवणम् इत्यस्य उपयोगः वाक्ये विभज्य प्रयोगे कर्तुम् इच्छामश्चेत् यत् कर्मपदमस्ति तस्य षष्ठी विभक्ति कर्तव्यम्। अधुना षष्ठी विभक्ति कर्मपदं किम् आसीत्? व्याख्यानं, तस्य षष्ठी क्रियते चेत् छात्राः व्याख्यानस्य श्रवणं कुर्वन्ति। तद्वत् वयं निर्बलान् न उपहसामः, अत्र उपहसनम् इति लुट् प्रत्ययान्तरूपं भवति चेत् वयं निर्बलानाम् उपहासः अथवा उपहसनं न कुर्मः इति रूपम्। एतद् अभूत् सकर्मक विषये। यदा धातु अकर्मकः वर्तते, अकर्मक धातु मध्ये यदा क्रियापदम् अकर्मकं वर्तते, इन्ट्रान्सिटिव् वर्तते, तदा वाक्ये कर्मपदं न उपयुज्यते चेत् तत्र का गतिः? प्रथमे नियमे तो एवम् उक्तं, यदि विभज्य वाक्यस्य विभज्य प्रयोगः यदा कर्तव्यः तदा कर्मपदस्य षष्ठी भवति इति नियमः, किन्तु यः धातु अकर्मकः तत्र का गतिः इति चेत् तत्र यत् कर्तृपदं वर्तते खलु तस्य एव षष्ठी विभक्ति उपयुज्यते। यथा फलं पतति, अत्र फल एव कर्ता, पतन इति तस्य विभज्य प्रयोगः, पतति इत्यस्य विभज्य प्रयोगः क्रियते चेत् ल्युट् प्रत्यय आनीय स्थापयामः, पतनम् इति ल्युट् प्रत्ययान्तरूपम्। यदा ल्युट् प्रत्ययान्तरूपम् उपयोजनीयं तदा कर्तृपदस्य षष्ठी कर्तव्या। फलस्य पतनं भवति, वृक्षस्य वर्धनं भवति एवम्। ज्ञातम् एतत्? एवं भवन्तः वाक्यानि अधुना अत्र सन्ति, तेषाम् अर्थं प्रतिपादयन्तु, वदन्तु, अर्थं वदन्तु। क्षम्यतां महोदय, एका शङ्का वर्तते, पृच्छामि किम्? पृच्छन्तु। अत्र उपहासं करोति, उपहासम् इति कः किं रूपं महोदय? उपहासः तत्र भिन्नः प्रत्ययः अस्ति। धाय् प्रत्ययः वा? धाय् प्रत्ययो कृत्वा तत्र
हासः इति रूपं निर्मीयते। कथं भवति तत्र प्रतिपादयामि तावत् भवन्तः अर्थं प्रतिपादयन्तु। एतेषां वाक्यानाम् अर्थं वदन्तु तावदहं वदामि। एकैकं वदन्तु। अहम् अहम् अलङ्करोमि। हम्म, अलङ्करोमि। भावे घञ् भवति तत्र घञ् प्रत्ययस्य घकारस्य संज्ञा लषक्व तद्धिति इत्यनेन अवशिष्यते अ। इत्वात् आदिवृद्धिः भवति तद्धितेषु अचामादेः हस् इत्यत्र हास इति भवति। ओके, हाँ, उच्यतां तृप्ति जी। परन्तु घञ् प्रत्यय तद्धित प्रत्यय अस्ति न वा? तद्धितेषु अचामादेः इति तु तद्धित् प्रत्ययानां कृते एव भवति खलु? वा अन्ये नियत प्रत्ययाः सन्ति तेभ्यः अपि भवति? अचय् इति इत्यनेन वृद्धिः भवति इति मन्ये। तद्धितेषु घञ् प्रत्ययः तद्धित् प्रत्ययः घञ् हासः न घञ् प्रत्ययः न अयं तु भावार्थे कृदन्त प्रत्यय एव। भावार्थे कृदन्त प्रत्ययः स्यात् महोदय। हाँ, अयं कृदन्त प्रत्ययः भावे घञ् इति कृदन्तः घञ् इति कृदन्त प्रत्ययः। भवतां प्रश्नः कः? न अहम् एवमेव ज्ञातुम् इच्छामि यत् कः प्रत्यय इति। घञ् प्रत्ययः अस्ति वा अन्य कोऽपि प्रत्ययः अस्ति इति? न न न, अयम् अत्र धातोः यदा रूपं निर्मीयते तदा कृदन्त प्रत्ययम् उपयुज्य निर्मीयते। हास इति हस् धातोः निर्मितं। तद्धितेषु किं भवति एकस्मात् शब्दात् अपरः शब्दः निर्मीयते इति कृत्वा अयं तद्धितः न। अस्तु महोदय, धन्यवादः। अहं शरीरम् अलङ्करोमि। अत्र शरीरम् इति कर्मपदं वर्तते। तस्य कर्मपदस्य षष्ठी कुर्मः तथा अलङ्करणम् इति ल्युट् प्रत्ययान्तं रूपम्। तद्धितेषु अचमादि इत्यनेन न भवति अचोयन् इति इत्यनेन सूत्रेण आदिवृद्धिर्भवति। हा, तत्र परिहास इत्यत्र हस धातोः हासः अचोयन् इति इत्यनेन भवति। ग्रन्थेषु अचोयन् इति सूत्रं प्रचलति। धन्यवादः महोदय। अग्रिमं वाक्यम् उच्यताम् अर्थः। ते कक्ष्यां प्रविशन्ति। ते कक्ष्यायाः प्रवेशं कुर्वन्ति। समीचीनम्। अग्रे। You want to say meaning of it? मीनिंग अगला वाला सेंटेंस मीनिंग के साथ। Okay. त्वं कार्यं निर्वहसि। हम्म त्वं कार्यस्य निर्वहणं करोषि। हम्म सः सूचनाम् उद्घोषयति। हम्म सः सूचनायाः उद्घोषणं करोति। हम्म सा व्यवस्थां परिशीलयति। सा व्यवस्थायाः परिशीलनं करोति। गच्छामि गमनं करोमि। परिहरति परिहरणम् और परिहारं करोति। अन्वेषणं करोषि। चिन्तनं कुर्मः। लालनं कुरुतः। हम्म नमनं कुर्वः। पठनं कुर्मः। हम्म। रमणं करोमि। इति अनुसरणं कृत्वा वस्तुतः बोध वाक्यानि आसन्। आच्छादनं कुर्वन्ति। हम्म एतेषां भवन्तः उपयोगं कुर्वन्तु। गच्छामि इत्यस्य गमनं करोमि इति एकं वाक्यं निर्मातव्यम्। अहं किं करोमि? अहं गमनं करोमि। हम्म? अहं
परिहरणम् उपायस्य परिहारं करोमि। अहम् अन्वेषणं करोमि। अहं कस्य अन्वेषणं करोमि? अहं रामस्य अन्वेषणं करोमि, देवस्य अन्वेषणं करोमि। अहं चिन्तनं कुर्मः, वयं चिन्तनं कुर्मः। कस्य चिन्तनं कुर्मः? देवस्य देवस्य अथवा विषयस्य परीक्षायाः इत्यादिकं किमपि कर्तुं शक्यम्। एतत् सर्वं करणीयं, वाक्यानि रचनीयानि। अत्र मया कंसमध्ये एकं पदं स्थापितं, तस्य उपयोगः वाक्ये भवेत्। यथा अहं पाठस्य वाचनं करोमि, का मम स्मरणं करोति? एवमेव भवद्भिः अपि वाक्यानि निर्मातव्यानि। अहं गीताश्लोकस्य स्मरणं करोमि। अत्र प्रथमं वाक्यम् अहं वाचनं करोमि। अहं वाचनं करोमि। कस्य वाचनं करोमि? पाठस्य पाठस्य। पाठस्य वाचनं करोमि। विद्यार्थी ज्ञानस्य अर्जनं करोति। विद्यार्थी ज्ञानस्य अर्जनं करोति। अत्र द्वितीयं वाक्यम् अत्र वर्तते। तृतीयं सः डैश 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 स्मरणं करोति। सः मां स्मरणं करोति। मम स्मरणं करोति। मम इति षष्ठी। मम मे, सः मे स्मरणं करोति अथवा मम स्मरणं करोति। साधु। अग्रिमं वदन्तु, येन शक्यते चेत् वदन्तु। ते अतिथेः आह्वानं कुर्वन्ति। ते अतिथेः आह्वानं कुर्वन्ति। अग्रिमम् सः कृष्णफलकस्य मार्जनं करोति। सः कृष्णफलकस्य मार्जनं करोति। साधु। वयं हम्म, वयम् इतिहासस्य लेखनं कुर्मः। वयम् इतिहासस्य लेखनं कुर्मः। साधु। अग्रिमम् सा यानानां प्रक्षालनं करोति। यानानाम् इति बहुवचनं। साधु। अग्रिमम् योजनायां हम्म, अहं योजनायाः उद्घोषणं करोमि। योजनाः इति बहुवचनं खलु, तस्य बहुवचनं न, योजनायाः। न, षष्ठी बहुवचनं। योजनाः बहुवचन अस्ति, योजनायां योजनानां। योजनानां घोषणं करोमि। समीचीनं। साधु। अग्रे ते देवानां देवानां पूजनं कुर्वन्ति। ते देवानां पूजनं कुर्वन्ति। साधु। त्वं कार्यक्रमाणाम् उद्घाटनं करोषि। हम्म, से ईश्वरः जगतस्य धारणं करोषि। जगतः धारणं करोति। जगत् इति तकारान्तशब्दः, तस्य षष्ठी एकवचनं भवति जगतः। ओ जगतः। जगतः पितरौ वन्दे, प्रसिद्धं खलु। हम्म, अग्रे त्वं वस्त्रस्य एकं वचनं, बहुवचनमपि शक्यते। वस्त्राणां धारणं करोषि। बहूनां वस्त्राणां धारणं। ते हम्म, प्रतिभायाः प्रदर्शनं कुर्वन्ति। ते कुर्वन्ति प्रतिभायाः प्रदर्शनं कुर्वन्ति। अस्तु। अत्र अयं ल्युट् प्रत्ययान्तरूपं नाम सर्वाण्यपि रूपाणि धातूनाम् अस्माभिः ज्ञातव्यानि। अनन्तरं तेषां वाक्येषु उपयोगः कर्तव्यः। मया एकं पत्रं प्रेषितमासीत्, पश्यन्तु, बहुभ्यः दिनेभ्यः प्राक्। अहम् उद्घाटयामि अत्र।
प्रगतं प्रगतं किञ्चित् प्रदर्शयामि। गच्छति इत्यस्य ल्युट् प्रत्ययान्तरूपं किं भवितुम् अर्हति? गमनम। गमनम्। अत्र पुनः एक कॉलम वर्धयामि, ल्युट् प्रत्ययमपि अत्र स्थापयामि। एकं वाक्यं निर्मान्तु तस्य उपयोगं कृत्वा। रामस्य गमनम अयोध्यायाः भवति। गमनम् इति साधु। ततः पठनम् अस्य वाक्यस्य उपयोगः। शत्रु ल्युट् प्रत्यय ल्युट् इत्यस्य योरणाकौ इत्यनेन अण् प्रत्ययः भवति, तेन गमनम् इति भावार्थे अस्य प्रयोगः गमनम्। हा, पठनमभूत्, पठनस्य उपयोगः कृतः वा? अहं भगवद्गीतायां पठनं करोमि। भगवद्गीतायाः, भगवद्गीतायाः, ओके। अहं भगवद्गीतायाः पठनं करोमि। लेखनम् इत्यस्य न भवता मा लिखतु, वयं वदामः खलु, अहम् अहम् रूपाणि वदामः। अहम् सर्वान् पृच्छतु। अहम् एकैकं वदन्तु, क्रमेण वदन्तु। यतोहि भवता लिखितं यत् लेखनम् इति तु भवेत् अभवत्। भवतः अहं पत्रस्य लेखनं करोमि। हा, अग्रिममपि वदन्तु, ततः अहम् अग्रे लेखिष्यामि वाक्यानन्तरम्। सा अहं गीतस्य श्रवणं करोति। सा गीतस्य श्रवणं करोति। हा, अधुना किञ्चित् समस्या। उपवेशनं। हा, उपवेशनम् इति साधुप्रयोगः, नाम वाक्ये अपि उपयोगं वदन्तु अस्य। धातुः यदा वाक्ये उपयोगं करिष्यन्ति तस्मात् प्राक्, वाक्ये उपयोजनात् प्राक् सः धातुः सकर्मकः वा अकर्मकः वा इति द्रष्टव्यम्। साधुः अकर्मकः इति भाति महोदय, अतः अकर्मकः एव। अकर्मकत्वात् तत्र कर्मपदस्य षष्ठी न भविष्यति, कर्तृपदस्य षष्ठी भविष्यति। तर्हि बालकस्य उपवेशनं भवति। बालकस्य आसने अथवा आसन्दे उपवेशनं भवति इति तथैव। स्था धातु स्थापनं स्थानम् स्थानम् उत्थानम् स्थानम्। अत्र पुनः तिष्ठनं ते तिष्ठति तिष्ठ इति मूलरूपं स्था धातोः ल्युट् प्रत्ययः, ल्युट् प्रत्ययस्य स्थाने अण् आदेशः स्थान स्थान इति रूपं भवति। उत् उपसर्गपूर्वकं स्थानम् इति कुर्मः। उत्स्थानम् उत्स्थानम् इति स्थानम्। पुनः अकर्मकः अयं धातुः इति कृत्वा बहुवारम् अस्य प्रयोगः न दृश्यते। हाँ, अस्य वाक्यं पितुः आसन्दतः उत्थानम् उत्स्थानं भवति। साधु। अग्रे हस इति धातुः वर्तते, तस्य किं भविष्यति? हसनं। हसनं। पुनः अयं धातुः कीदृशः? अकर्मक धातु। अकर्मकः। अकर्मकत्वात् कर्तृपदस्य षष्ठी विभक्तिः। एतद् भवति वा, बालकस्य हसनं सुन्दरम् इति भवेत् वा?
अधुना अकर्मक क्रियापदानाम् उपयोगः यदा क्रियते तदा भवति इति क्रियापदस्य उपयोगः भवेत् अग्रे लुट् प्रत्ययान्तेन रूपेण सह। बालकस्य हसनं सुन्दरं भवति इति। बालकस्य हसनं वस्तुतः भावदर्शनीयं चेत् बालकस्य हसनम् इति। साधु तद्वत् अग्रे अपि रुदनं रुदनं न रोदनं रोदनं रुद् इति धातु रोदनं वा चेत् तस्य रोदनम् इति भवेत्। तस्मात् रोदनं नियमः कः? यदि रूपान्ते ह्रस्वस्वरः वर्तते तस्य ह्रस्वस्वरस्य गुणः भवति रोद इति भविष्यति। ततः अण् प्रत्यय योरणातु इत्यनेन अण् प्रत्ययः रोदन इति शब्दः। वाक्य उपयोगः सेम् बालकस्य रोदनं क्लेशदायकं भवति। अग्रे कृद् धातोः किं भवेत्? क्रोधनं न न न वयं कर्म कुर्मः प्रयत्नं कुर्मः रोदनम् इति वाक्यं वदन्तु। अन्य कोऽपि अपि वदतु मम भगिन्यः ये सन्ति ते कृपया वदतु सर्वैः प्रयत्नः विधातव्यः अत्र एका शङ्का क्रोधनम् इत्यत्र नकारस्य मूर्धन्ये नकारः भवेद् वा? न धकार न अस्ति चेत् न भवेत् साधु वाक्य बालकस्य रोदनं दृष्ट्वा माता Can we say किं करोति? कृष्णः शिशुपालस्य क्रोधनं करोति? न न न न, अत्र पुनः क्रुध्यति इति पुनः भाववाचकम् इति कृत्वा कर्मकं लज्जा सत्ता स्थिति जागरणं वृद्धि क्षय भय जीवति मरणं शयन क्रीडा रुचिदीप्त्यर्थं धातुगणं तम् अकर्मकम् आहुः इति वदन्ति खलु। तत्र काइंड ऑफ स्थिति धनम् इति स्थिति वर्तते इति कृत्वा अकर्मकः। अकर्मकत्वात् कृष्णस्य क्रोध सर्वाणि सूत्राणि भवता मनसि एव स्थापितानि खलु। सन्ति कानिचन सर्वाण्यपि न स्मर्यन्ते मया। राज्ञः क्रोधनं यस्य उपरि क्रोधः दर्शितव्यः तस्य चतुर्थी कर्तव्या। चोराय अथवा सप्तमी अपि शक्यते चोरे राज्ञः क्रोधनं भवति इति। तस्य अधिकरणं किं? चोरः एव। अस्तु अग्रे प्रणम्यं प्रणम्य प्रणमति नम इति धातोः ल्युट् प्रत्ययस्य स्थाने अन् प्रत्ययं कृत्वा किं भवेत्? प्रसिद्धः नमनं नमनं प्रणमनं प्रणमनम् इति। प्रणमनम् अथवा नमनम् इति अपि शक्यते। भवन्तः सरलं वदन्तु नमनम्। ओके नमनं लिखामि। वाक्यं अर्चकः देवस्य नमनं करोति। अर्चकः देवस्य नमनं करोति। अत्र शानच् प्रत्ययः एतैः धातुभिः सह न भविष्यति। यतोहि शानच् आत्मनेपदीभ्यः भवति इति कृत्वा तत्र तस्य उपयोगः न कॉलम निष्कात्। अग्रे गायनं गानम् इति भवति। गायनमपि साधु एव। गानं वदन्तु।
मातुः गायनं करोति। कः करोति? श्लोकस्य गायनं करोति। माता इति कर्ता। मा- अयं हाँ, सकर्मकधातुः। उसकी षष्ठी नहीं होगी। ओके। सकर्मकत्वात् हाँ। कर्मपदस्य। हम्म। बालकः श्लोकस्य गायनं करोति। डन्। गानं करोति, गायनं करोति। अग्रे। नर्तिका हम्म, नर्तनं नर्तनं। नियमान् स्मरन्तु हा। मया उक्तं नृत् इति धातु वर्तते। अत्र उपान्त्यरस्वस्वरः ऋकारः। ऋकारस्य गुणः क्रियते चेत् अर् इति अर् भवति। नर्तनम् इति अभूत्। नर्तनं वदन्तु। अस्य अयमपि धातुः अकर्मकः। नर्तिका बालिकायाः नर्तनं पश्य। हम्म, साधु। अग्रे। स्नानं हम्म, स्न श्न इति धातु वर्तते। तत् स्नानं नुट् आगमः इत्यादिकं कृत्वा स्नानम् इति भवेत्। स्नपनम् इति अपरः धातुः। अग्रे। अस्य उपयोगः वाक्ये। भाविकः गंगा नद्यां स्नानं गङ्गानदी। करोति। क्षम्यताम्। हाँ, भक्तः गङ्गानद्यां स्नानं करोति। स्नानं करोति। अग्रे। इति नियमः नास्ति कर्मपदं भवेदेव इति अपि नियमः नास्ति। हा, भक्तः गङ्गानद्यां स्नानं करोति इति अपि शक्यते। पचति। पचनं पचनं पचनम् इति। पचनं पाचनं वा अत्र दीर्घ न भवति? दीर्घ न, यतोहि सुधायाः पचनम् इत्यस्य यदि अयं धातुः नाम भवन्तः तस्य किं शानच् इति नाट् शानच् निजन्त वयं योजयामः आमाम्। इति भवति। फलस्य पचनं भवति, अपने आप ही होता है ना। सो फलस्य पक्वं पक्वतां याति फलं, तद्वत् फलस्य पचनं भवति इति एकं वाक्यं कर्तुं शक्यते। अथवा माता अन्नस्य पाचनं करोति इति शक्यते। हम्म, अग्रे। करोति। कुर्वन् हम्म, कृ इति धातु वर्तते। कृ इति धातोः कृ करणं करणं। गुणः भवति तावदेव। अन् प्रत्ययः उपयुज्यते। कर् इति अभूत् गुणः, ततः अन् प्रत्ययः करणम् इति अभूत्। हम्म, अस्य उपयोगः विभज्य एव कर्तव्यः इति अपि नियमः नास्ति। मया एवमेव उक्तम्। अस्माभिः परिचितः अस्य उपयोगः इति कृत्वा मया विभज्य प्रयोगः अत्र उच्यते। अन्यदपि वाक्यं कर्तुं शक्यते। करणं कार्यस्य करणं कार्यस्य कर्तव्यं। कार्यस्य करणम् अपि भवेत्। देयर शुड बी सम इंस्ट्रूमेंट टू परफॉर्म दैट एक्शन। कार्यस्य करणम् इत्यादिकम्। अग्रे। स्था धातु पुनः स्थानं निमेषद्वयम् अवशिष्यते। पूर्वं किं कुर्मः? इमानि रूपाणि
साधयामः स्थानमित्यतः अग्रे वयम् अनन्तरं वाक्यानि रचयामः। अग्रे खादन् इत्यस्य खादति इत्यस्य खादनं खादनम्, अस्य पानं पानं, पा इति मूलधातु इति कृत्वा तत्र पानं साधु। अग्रे उक्तं वदनं वद इति धातु वदनं वदनम्। वदनं अग्रे कर्ष कर्षण। कर्षण कर्षणं हम्म, कर्षणं तथैव वर्षणं वर्षणं वर्षणम्। अग्रे चिन्तनं चिन्तनम् इति भवति साधु। अग्रे प्रक्षालनं प्रक्षालनं प्रक्षालनम् इति। मार्जनं मार्जनं पाठनं हम्म, हाँ, अग्रे पाठनं पाठनं पाठनम् साधु। पूजनं पूजनम् इति भवति। अग्रे कर्तनं कर्तनम् इति साधु। ज्वलनं ज्वालयति इति निजन्त कृत्वा ज्वालनम् इति कुर्मः। अरे ऐसा क्यों हो रहा है? हम्म, ज्वलनं ज्वालनं तो आ ही नहीं रहा है वहां। ओके, स्थापयामि चेत् किम् अभूत्? हम्म, तत्र काचित् समस्या इति ये जलता नहीं है इसलिए जी, स्थापनम्। अग्रे प्रकाशनं प्रकाशनं, काशे इति धातोः प्रकाशनम् उत्थापनं उत्थापनम्। अभूत्। अस्य किं का समस्या जाता? अत्र किञ्चित् अस्ति वा?